तस्य श्रीशिनेश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः शिनेश्चरो देवता त्रिष्टुप् छन्दः शिनेश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणान्तको रौद्रयमोधबभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतायो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाच्च दुर्गाणि वनानि यत्र सेनानिशेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माषगुणान्नदानैः लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रन्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मः तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात् गृहाद्गतो येन पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयम्भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारुग्यजुस्साममूर्तिः तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्तः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनेश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातुरुद्धाय यः पठेत् शनेश्चरकृता पीडा न कदाचिद्भविष्यति अस्य श्रीशिनेश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः शिनेश्चरो देवता त्रिष्टुप् छन्दः शिनेश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणान्तको रौद्रयमोधबभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतायो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः
किं पुरुषो रगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रः पशवो मृगेन्द्र वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाच्च दुर्गाणि वनानि यत्र सेनानि शेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माषगुणान्नदानैः लोहेन नीलाम्बरदानतुवा प्रीणाति मन्त्रन्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मः तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात् गृहाद्गतो येन पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयम्भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारुग्यजुस्साममूर्तिः तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातुरुद्धाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद्भविष्यति अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणान्तको रौद्रयमोधबभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतायो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो रगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रः पशवो मृगेन्द्र वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाच्च दुर्गाणि वनानि यत्र
सेनानिशेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माषगुणान्नदानैः लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रन्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ज्ञानगतोऽपि सूक्ष्मः तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात् गृहाद्गतो येन पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारुग्यजुस्साममूर्तिः तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पटेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातुरुद्धाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद्भविष्यति अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणान्तको रौद्रयमोध बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतायो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाच्च दुर्गाणि वनानि यत्र सेनानिशेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माषगुणान्नदानैः लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रन्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां
यो योगिनां ध्यानगतोऽपि सूक्ष्मः तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात्। गृहाद्गतो येन पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारुग्यजुस्साममूर्तिः तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च। पठेत् सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थ पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातुरुद्धाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद्भविष्यति। अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः। शनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणान्तको रौद्रयमोध बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः। नित्यं स्मृतायो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाच्च दुर्गाणि वनानि यत्र सेनानिशेषाः पुरपत्तनानि। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माषगुणान्नदानैः लोहेन नीलाम्बरदानतो वा। प्रीणाति मन्त्रन्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां। यो योगिनां ध्यानगतोऽपि सूक्ष्मः तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात्। गृहाद्गतो येन पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारुग्यजुस्साममूर्तिः
तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यप्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थ पिंगलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातुरुद्धाय यप्पठेत् शनैश्चरकृता पीडा न कदाचिद्भविष्यति इति श्रीदशरथकृतं श्रीशनैश्चराष्टकं सम्पूर्णम्।